अथ अष्टमः सर्गः। ततो नीलाम्बुदप्रख्यः प्रहस्तो नाम राक्षसः अब्रवीत् प्राञ्जलिर्वाक्यं शूरः सेनापतिस्तदा। देवदानवगन्धर्वाः पिशाचपतगोरगाः सर्वे दर्शयितुं शक्या किं पुनर्मानवोरणे। सर्वे प्रमत्ता विश्वस्ता वञ्चिता स्म हनूमत न हि मे जीवतो गच्छेन् जीवन् स्वभनगोचरः। सर्वां सागरपर्यन्तां शशैलभनकाननां करोम्यवानरां भूमि माज्ञापयतु मां भवान्। रक्षां चैव विधास्यामि वानरादरजनीचर नागमिष्यति ते दुःखं किञ्चिदात्मापराधजम्। अब्रवीत्तमसं क्रुद्धो दुर्मुखो नाम राक्षस इदं न क्षमणीयं हि सर्वेषां नः प्रदर्शनम्। अयं परिभवो भूयः पुरस्यान्तःपुरस्य च श्रीमतो राक्षसेन्द्रस्य वानरेन्द्रप्रदर्शनम्। अस्मिन् मुहूर्ते गत्वैको निवर्तिष्यामि वानरान् प्रविष्टान् सागरं भीम मम्बरं वारसातलम्। ततो ब्रवीत्सु संक्रुद्धो वज्रदंष्ट्रो महाबलः प्रगृह्य परिघं घोरं मांसशोणितदूषितम्। किं नो हनूमता कार्यं कृपणेन तपस्विना रामे तिष्ठति दुर्धर्षे सुग्रीवेऽपि स लक्ष्मणे। अद्य रामं ससुग्रीवं परिघेण स लक्ष्मणम् आगमिष्यामि हत्वैको भिक्षोभ्य हरिवाहिनीम्। इदं ममापरं वाक्यं शृणु राजन्यदीच्छसि उपायकुशलो ह्येव जयेच्छत्रूनतन्द्रितः। कामरूपधराः शूरा सुभीमा भीमदर्शनाः राक्षसानां सहस्राणि राक्षसाधिपनिश्चिताः। काकुत्स्थमुपसङ्गम्य बिभृतं मानुषं बभूः सर्वैः सम्भ्रमा भूत्वा ब्रुवन्तु रघुसत्तमम्। प्रेषिता भरतेनैव भ्रात्रा तव यवीयसा सैसेनां समुत्थाप्य क्षिप्रमेवोपयास्यति। ततो वयमितस्तूर्णं शूलशक्तिगदाधराः चापबाणासि हस्ताश्च त्वरितास्तत्र यामहे। आकाशे गणशः स्थित्वा हत्वा तां हरिवाहिनीम् अश्मशस्त्रमहावृष्ट्या प्रापयामयमक्षयम्। एवं चेदुपसर्पेता मनयं रामलक्ष्मणौ अवश्यमपनीतेन जहतामेव जीवितुम्। कौम्भकर्णिस्ततो वीरो निकुम्भो नाम वीर्यवान् अब्रवीत् परमक्रुद्धो रावणं लोकरावणम्। सर्वे भवन्तस्तिष्ठन्तु महाराजेन सङ्गताः अहमेको हनिष्यामि राघवं सह लक्ष्मणम्। सुग्रीवं सहनूमन्तं सर्वांश्चैवात्र वानरान् ततो वज्रहनुर्नाम राक्षसः पर्वतोपमः। क्रुद्धः परिलिहन् शृक्कां जिह्वया वाक्यमब्रवीत् स्वैरं कुर्वन्तु कार्याणि भवन्तो विगतज्वराः।
एकोहं भक्षयिष्यामि तां सर्वां हरिवाहिनीं स्वस्थाः क्रीडन्तु निश्चिन्ता पिबन्तु मधुवारुणम् अहमेको वधिष्यामि सुग्रीवं सह लक्ष्मणं सांगदं च हनुमन्तं सर्वांश्चैवात्र वानरान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे अष्टमः सर्गः।